कराधौतपदां हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम्। प्रकृतिः पञ्चभूतानि ग्रहा लोकास्वरास्तथा दिशः कालश्च सर्वेषां सदा कुर्वन्तु मङ्गलम्। महेन्द्रो मलयः सह्यो देवतात्मा हिमालयः ध्येयो रैवतको विन्ध्यो गिरिश्चारावलिस्तथा गंगा सरस्वती सिन्धुर्ब्रह्मपुत्रश्च गण्डकी कावेरी यमुना रेवा कृष्णा गोदा महानदी अयोध्या मथुरा माया काशी कांची अवंतिका वैशाली द्वारिका ध्येया पुरी तक्षशिला गया प्रयागः पाटलीपुत्रं विजयानगरं महत् इन्द्रप्रस्थं सोमनाथस्तथा मृतसरः प्रियम्। चतुर्वेदाः पुराणानि सर्वोपनिषदस्तथा रामायणं भारतं च गीता सद्दर्शनानि च जैनागमास्त्रिपिटका गुरुग्रन्थः सताङ्गिरः एष ज्ञाननिधिश्रेष्ठः श्रद्धेयो हृदि सर्वदा। अरुन्धत्यनसूया च सावित्री जानकी सती द्रौपदी कण्णगी गार्गी मीरा दुर्गावती तथा लक्ष्मीरहल्या चन्नम्मा रुद्रमाम्बा सुविक्रमा निवेदिता शारदा च प्रणम्या मातृदेवताः। श्रीरामो भरतः कृष्णो भीष्मो धर्मस्तथार्जुनः मार्कण्डेयो हरिश्चन्द्रः प्रह्लादो नारदो ध्रुवः हनुमान् जनको व्यासो वसिष्ठश्च शुको बलिः दधीचि विश्वकर्माणौ पृथुवाल्मीकिभार्गवाः भगीरथश्चैकलव्यो मनुर्धन्वन्तरिस्तथा शिबिश्च रन्तिदेवश्च पुराणोद्गीतकीर्तयः बुद्धा जिनेन्द्रा गोरक्षः पाणिनिश्च पतञ्जलिः शङ्करो मध्वनिम्बार्कौ श्रीरामानुजवल्लभौ झूलेलालोऽथ चैतन्यस्तिरुवल्लुवरस्तथा नायन्मारालवाराश्च कम्बश्च बसवेश्वरः देवलो रविदासश्च कबीरो गुरुनानकः नरसिस्तुलसीदासो दशमेशो दृढव्रतः। श्रीमच्छङ्करदेवश्च बन्धू सायणमाधवौ ज्ञानेश्वरस्तुकारामो रामदासः पुरन्दरः विरसा सहजानन्दो रामानन्दस्तथा महान्। वितरन्तु सदैवैते दैवीं सद्गुणसम्पदम्। भरतर्षिः कालिदासः श्रीभोजो जकणस्तथा सूरदासस्त्यागराजो रसखानश्च सत्कविः रविवर्मा भातखण्डे भाग्यचन्द्रः स भूपतिः कलावन्तश्च विख्याता स्मरणीया निरन्तरम्। अगस्त्यः कम्बुकौण्डिन्यौ राजेन्द्रश्चोलवंशजः अशोकः पुष्यमित्रश्च खारवेलः सुनीतिमान् चाणक्यचन्द्रगुप्तौ च विक्रमः शालिवाहनः समुद्रगुप्तः श्रीहर्षः शैलेन्द्रो बप्परा लाचिद्भास्करवर्मा च यशोधर्मा च हूणजित् श्रीकृष्णदेवरायश्च ललितादित्य उद्बलः मुसुनूरी नायकौ तौ प्रतापः शिवभूपतिः रणजित्सिंह इत्येते वीरा विख्यातविक्रमाः। पुराणाः। वैज्ञानिकाश्च कपिलः कणादः सुश्रुतस्तथा चरको भास्कराचार्यो वराहमिहिरः सुधीः। नागार्जुनो भरद्वाज आर्यभट्टो वसुर्बुधः ध्येयो वेङ्कटरामश्च विज्ञा रामानुजादयः। रामकृष्णो दयानन्दो रवीन्द्रो राममोहनः रामतीर्थो रविन्दश्च विवेकानन्द उद्यशाः। दादाभाई गोपबन्धुस्तिलको गान्धिरादृताः रमणो मालवीयश्च श्रीसुब्रह्मण्यभारती। सुभाषः प्रणवानन्दः क्रान्तिवीरो विनायकः ठक्करो भीमरावश्च फुले नारायणो गुरुः। संघशक्तिप्रणेतारौ केशवो माधवस्तथा स्मरणीयाः सदैवैते नवचैतन्यदायका।